व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन् माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। तत्रापि शङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रस्य व्याख्यानं ह्यस्तनात् चलति। यस्य व्याख्यानं पूर्वदिने सञ्जातम् एतस्मिन् सूत्रे तदस्ति अनकारान्तस्याल्लोपे इति वार्तिकम्। यत्र अत्र पुत्रपत्योः इत्यत्र कीदृशं स्वरूपम् इति विषये विचारः चलति। तत्रैव उक्तमासीत् यत् अनकारान्तस्य अल्लोपे प्रयोजनं वर्तते। तक्षणात् तक्षणे इति तक्षण इति शब्दः टा विभक्तौ सत्याम् अनुबन्धलोपे भवसंज्ञायां जातायाम् अत्र अनः अकारस्य लोपो नहि सूत्रेण लोपे णत्वादिकारे कृते सति तक्षणात् तक्षणे इत्यादि रूपं भवति। अत्र किं स्यात् त इत्यत्रापि प्राप्नोति। तक्षण इत्यत्र त घटकस्य अकारस्य लोपः प्राप्नोति अनकारान्तस्य इति विषये, अथ च अनघटकस्य अकारस्य लोपः प्राप्नोति। अनन्त विकारेण सदेशस्य कार्यं भवति यदा एवं स्वीक्रियते तदा अत्र दोषः न भवति। अत्र अन्त्यस्य भवति, आदेर न भवति। तत्र एतस्य विषयेपि विचारः सञ्जातः, यतोहि एतदपि प्रयोजनम् एतस्य न भवितुमर्हति। अनः अकारं विशेषयिष्यामः, अनः यः अकारः तस्य लोपः भवति इत्युक्ते अत्र दोषः न स्यात्। एवम् अपि अनसा अनसे इत्यत्र प्राप्नुयात् यदा इत्थम् उच्यते तदा उच्यते अनकारेण अंगं विशेषयिष्यामः। अना अकारम् अनकारान्तस्य अंगस्य अनः यः अकारः तस्य लोपः भवति, एवं तत्र स्वरूपं स्यात्। परन्तु एवमपि अनस्तक्षणे इति प्रयोगः यः वर्तते तत्र अन इति द्वयं वर्तते। अना इत्यत्रापि अन वर्तते, तक्षण इत्यत्रापि अन वर्तते। तो उभयोः अन इत्यनयोः अकारस्य लोपः प्राप्नुयात् इति अत्र प्रयोजनम् अत्र दत्तं, दोषो दत्तः। तदा उच्यते कार्यकालं संज्ञापरिभाषां यत्र कार्यं तत्रोपस्थितं द्रष्टव्यम् इति रीत्या अत्र यदा अनस्तक्षण ट इत्यवस्थायाम् एव एतस्य भवसंज्ञा भवति, अतः अत्र तक्षण घटकस्य अनः अकारस्यैव लोपः स्यात्, अनघटकस्य अनः अकारस्य लोपः न स्यात्, अतः अत्रापि दोषो न भवेत्।
एवं तर्हि कार्यकालं संज्ञा परिभाषण यत्र कार्यं तत्रोपस्थितं द्रष्टव्यं भस्य इति तत्रोपस्थितम् इदं भवति यचिभम् इति तत्र यजादि परतया अर्थात यकारादि अजादि अव्यवहित पूर्वस्य अनः अंग संज्ञकस्य अनः अकारस्य लोपः भवति यदा एवं उच्यते तदा केवलम् अनस्तक्षण इत्यत्र तक्षण घटकस्य अनः अकारस्य एव लोपः स्यात् अन्यस्य न स्यात् तत्र दोषो न भवति एवं रूपेण समाधानं तत्र दत्तमासीत्। अत्र अपरं प्रयोजनं प्रस्तौति वार्तिककारः मृजेर्वृद्धिविधौ एतस्य प्रयोजनं वर्तते। अत्र प्रयोगः वर्तते न्यमार्ट् निपूर्वक मृज धातोः अत्र लङ् लकारस्य रूपं वर्तते न्यमार्ट् इति तत्र भवति। अत्र न्यमार्ट् इत्यत्र यः अत्र अडागमः लुङ् लङ् लृट् इति सूत्रेण विहितः वर्तते तस्यापि अकारस्य वृद्धिः स्यात् यदा अनन्त विकारेन्तस्य देशस्य इति तत्र परिभाषां नाङ्गीक्रियते। यदा चाङ्गीक्रियते तदा मृज धातु घटकस्यैव ऋकारस्य अचः अर्थात वृद्धि भवति अन्यस्य न भवति। तो न्यमार्ट् अटोपि वृद्धि प्राप्नोति अनन्त विकारेन्तस्य देशस्य कार्यं भवति इति न दोषः भवति। एतस्यापि विषये भाष्यकारः प्रतिपादयति एतदपि प्रयोजनं एतस्य अनन्त विकारेन्तस्य देशस्य न भवितुमर्हति। कथमिति अत्र परिभाषासूत्रं वर्तते इको गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उत्तिष्ठते। तर्हि अत्र इक् यदि पदं यदा भवति तर्हि इक् केवलं मृज् घटकः ऋकारः एव वर्तते न तु अकारः अट् विषयकः। अतः अत्र न दोषः। यथा परिभाषित गुणवृद्धि इति इकः एव वृद्धि भविष्यति एवमपि भवतु नाम अत्र न दोषः स्यात्। किन्तु यदा मृज धातोः सन् प्रत्ययः इडागमः अत्र द्वित्यादिकार्ये सति म मृज ई स इत्यवस्थायाम् अत्र उगन्तलघुस्थितिं गुणः प्राप्नोति अथ च मृजेर्वृद्धिति वृद्धि प्राप्नोति। सा वृद्धि यथा अत्र मृज घटकस्य ऋकारस्य भवति तथैव मी घटकस्य यतोहि अत्र सन्नतः इत्थं जायते तेन मी मृज इति मे मृज ईसा इति भवति। अत्रापि उभयत्र वृद्धिः स्यात्। तर्हि किं करणीयम् उच्यते अत्रापि दोषः नास्ति। अभ्यास निर्ह्रासेन ह्रस्वः भविष्यति। भवतु नाम वृद्धि ह्रस्वः इति सूत्रेण तत्र पुनः ह्रस्वः भवेत् तेन मिमार्जिषति इत्येव रूपं स्यात् भिन्नं रूपं न भवतु न। अतः अत्र न दोषः एवं अत्र समाहितवान्। अतः अन्यत् प्रयोजनं प्रस्तौति। किं च तत् अपरं प्रयोजनं वसोः संप्रसारणे च। अत्र वसोः संप्रसारणम् इति सूत्रं वर्तते। एतत् सूत्रं तावत् वस्वन्तस्य भवसंज्ञकस्य अङ्गस्य संप्रसारणं विदधाति। यथा अत्र विधवस् शब्दः वर्तते तो विधवस् शब्दे इत्यत्र वश शब्दः वर्तते तदघटकस्य वकारस्य भवसंज्ञकस्य अत्र संप्रसारणे सति संप्रसारणात् चैतन्य पूर्वरूपे सति विदु अस इति भवति विद उस इति भवति। वर्ण सम्मेलने विदुष स्वादिकार्ये सति विदुषः विदुषे
विदुषा एवं भूतानि रूपाणि एतस्य भवन्ति। अत्र किं भवेत्, विदुषा पश्य इत्यादौ यथा अत्र वसः संप्रसारणं भवति तथैव विद धातोः वकारस्यापि संप्रसारणं स्यात्। यतो हि सूत्रस्य अर्थः भवति वस्वन्तस्य भस् संप्रसारणं स्यात्। वस्वन्तं भसंज्ञकम् अङ्गम् अत्र वर्तते विदवश इति। तत्र यः यण् तस्य इक् इति संप्रसारणं भवति। यण् अत्र विघटकः वकारो, विद इत्यत्र विघटकः वकारः, वस् इत्यत्र वकारः, उभयत्र तत्र प्राप्नुयात्। किन्तु यदा अन्त्यविकारेऽन्तसदेशस्य इति परिभाषा स्वीक्रियते तो अन्त्यसंविवर्ती वस् घटकः वकारः भवति, तस्यैव तत्र संप्रसारणं भवति। विद घटकस्य वकारसंप्रसारणं नैव जायते, अतः अत्र न दोषः भवति। भाष्यकारः एतद् प्रयोजनं निरस्यति। सः कथयति एतद् प्रयोजनं नास्ति, न संप्रसारणे संप्रसारणम् इति प्रतिषेधः भविष्यति। अतः संप्रसारणं भवति, वस् घटकः यः संप्रसारणः वकारसंप्रसारणः संप्रसारणं सञ्जातं तत्र तस्मिन् संप्रसारणसंज्ञके उकारे परे विद घटकस्य वकारस्य अत्र संप्रसारणं न भविष्यति। तदा उच्यते न संप्रसारणे संप्रसारणम् इत्यस्य अर्थः भवति संप्रसारणाव्यवहित परे यः यण् तस्य संप्रसारणं न भवति इति तात्पर्यं वर्तते। किन्तु अत्र एवं नास्ति। अत्र मध्ये इकारस्य व्यवधानं वर्तते। अत्र इदकारेण व्यवहितत्वात् न प्राप्नोति। अत्र वस्तुतः विद इत्यत्र इकारस्य व्यवधानं वर्तते। वा ई द उस् इति स्वरूपं वर्तते। अत्र इकारस्य व्यवधानं वर्तते, दकारस्य व्यवधानं वर्तते। अत्र पूर्वं व्यवधानं इकारस्य इति कृत्वा इदकारेण व्यवहितत्वात् न प्राप्नोति इत्युक्तम्। क्वचित् दकारेण व्यवहितत्वात् न प्राप्नोति इत्यप्युक्तम्। अत्र इदकारेण इत्यस्य तात्पर्यं किं भवति? अर्थात् विद इत्यत्र वकारातिरिक्तम् अवशिष्टभागः इद इति वर्तते। अतः इद व्यवहितत्वात् न प्राप्नोति। तत्र संप्रसारणे न संप्रसारणे संप्रसारणम् इति निषेधः अत्र न प्रवर्तेत। फलतः अत्र आवश्यकता वर्तते। अतः एतत् प्रयोजनं एतस्य भवितुमर्हति। अग्रे तावत् अपरं प्रयोजनं दीयते युवादीनाञ्च संप्रसारणे प्रयोजनं वर्तते। युवादीनाम् इत्युक्ते युवन शब्दः मघवन शब्दः। युवन शब्दे मघवन शब्दे इत्यत्र दोषः। युवादीनाम् इत्युक्ते अत्र संप्रसारणे प्रयोजनं वर्तते। यूनः यूना यूने अत्र यकारस्यापि संप्रसारणं प्राप्नुयात्। श्वयुमघोना मतद्धिते इत्यादौ तद्वारणाय अत्र एवं उच्यते। यतो हि अत्र स्वयुव मघोना मतद्धिते इति सूत्रेण अत्र संप्रसारणं प्राप्नोति। अतः युवादीनां च संप्रसारणे प्रयोजनं यूनः यूना यूने अत्र यकारस्य प्राप्नोति अनंत विकारेन्तस्य देशस्य इत्युक्ते अत्र दोषः न भवति। किन्तु अत्रापि भाष्यकारः कथयति एतद् प्रयोजनं न भवितुमर्हति न संप्रसारणे संप्रसारणम् इति।
तस्य निषेधः भविष्यति संप्रसारणस्य यकार घटकस्य यकार संप्रसारण संप्राप्ति। उच्यते उकारेण विहुता तत्र दोषः न भवति यतोहि यदा व घटकस्य वकारस्य संप्रसारणम् उ भवति तस्मिन् संप्रसारणे परे युवन इत्यत्र यः यकारोत्तरवर्ती उकारः तस्य व्यवधानस्य सत्वात् अत्र संप्रसारणं न स्यात् व्यवहिता व्यवधानसत्वात् उकारेण व्यवहितत्वात् न प्राप्नोति। किन्तु अग्रे तत्र उच्यते एकादेशे कृते नास्ति व्यवधानम्। अत्र एकादेशः भवति। कथम् एकादेशः? अत्र यः युवन इत्यत्र यु घटकः उकारः अनन्तरं यः संप्रसारणस्य उकारः, उभयोः उकारयोः मध्ये सवर्णदीर्घे सति य ऊन् इति भवति। अत्र किं स्यात्? अत्र अचः परस्मिन् पूर्वविधौ इति सूत्रेण एकादेशः पूर्वविधौ स्थानविद् भवति। स्थानिद्भावात् तस्य व्यवधानं भवितुमर्हति। व्यवधानस्य तत्र सत्वात् न संप्रसारणे संप्रसारणम् इति निषेधः न प्रवर्तेत। पुनः यकार संप्रसारणस्य प्राप्तिर्भवति। अनन्त्यविकारेन्तस्य देशस्य इति परिभाषया तस्य वारणं जायते इति वदति। एकादेशः पूर्वविधौ स्थानविद् भवति। स्थानविद्भावात् व्यवधानमेव उच्यते। एवं तर्हि समानाङ्गग्रहणं तत्र चोदयिष्यति। समानाङ्गग्रहणम् इत्यस्य किं तात्पर्यं वर्तते? अर्थात् समान विषयक व्यवहारस्य आवश्यकता वर्तते। समानांग ग्रहणं तत्र चोदयिष्यति। एवं च व्यवधानेऽपि न दोषः। तो अत्र भिन्नस्य व्यवहारः भिन्नस्य व्यवधानं वर्तते। कस्यचित् तत्र भिन्नस्य तत्र तादृशं व्यवधानं नास्ति इति कृत्वा अत्र प्रवृत्तिः तथा न स्यात्। अर्थात् न संप्रसारणे संप्रसारणम् इति सूत्रे कस्यचित् यणः व्यवधाने सत्ये व्यवधानं मन्यते, अन्यस्य व्यवधानं नैव मन्यते इत्यर्थः। अतः अत्र अनन्तविकारेन्तस्य दोषस्य इति तस्य एतत् उदाहरणं भवितुमर्हति। अग्रे तावत् अपरं प्रयोजनं दीयते। ह्रोरुपधा ग्रहणं च। अत्र सूत्रं वर्तते ह्रोरुपधायाः दीर्घ इकः रेफान्तस्य वान्तस्य धातोः उपधायाः इकः दीर्घः भवति पदान्ते इति सूत्रार्थः वर्तते। पिपठीः पिपठीषौ पिपठीषाः इति तत्र प्रयोगः दत्तः वर्तते। पिपठीः इत्यत्र ह्रोरुपधायाः दीर्घ इत्यनेन दीर्घः भवति। तो अत्र ह्रोश्च उपधा ग्रहणं न कर्तव्यम्। ह्रोरुपधायाः दीर्घः इकः इति तदा उच्यते ये कस्मान् न भवति? अभिभर भवान्। उच्यते अनंत विकारेन्तस्य देशस्य इति दोषः न भवति अत्र। अतः अत्र तादृशं स्वरूपं नास्ति। अतः अत्र दीर्घाधिकार्यं न जायते। उच्यते एतदपि प्रयोजनम् एतस्य नास्ति। अत्र कश्चन न्यासः क्रियते। तो न्यासे कृते सति अयं दोषः वार्यते इति अत्र एवं भूतम् एतस्य उत्तरम् अत्र दत्तम्। अत्रैव अपरं वार्तिकं वर्तते। आदित्यदादिविधि संयोगादिलोपकुत्वढत्वभषभावषत्वणत्वे श्वति प्रसंगः। तो आदित्यदादि आदि विधौ त्यदादि विधौ
संयोगादिलोप कुत्व ढत्व भषभाव षत्व अणत्वेषु तत्र अतिप्रसंग नाम अतिव्याप्ति स्यात्। कथम? यदा आदिविधौ अतिप्रसंगे विषय कथयति धात्वादे शः सः धात्वादिभूता यः षकारः तस्य स्थाने तन्तसकारः भवति। एवं णोनः ण इत्यस्य स्थाने धात्वादेः यः णकारः तस्य नकारः भवति। तेन अत्र णोनः इत्यस्य प्राप्तिः णी प्रापणे इत्यत्र नेता इत्यत्रैव स्यात्। एवमेव शूंग प्राणि प्रसवे इति धातोः या शून्य अभिसवे इति धातोः शून्य सवे इति भवतु नाम या शूंग प्राणि प्रसवे इत्यपि भवति। अत्र त्रिच प्रत्यय कृते सति धात्वादे शः इति सकारे सति सोता इति रूपं भवति। तत्र नेता सोता इत्यत्र तु भवतु नाम भविष्यति, किन्तु अत्र न स्यात्। यदा अत्र नमति सिंचति अत्र णम धातुः भवति उपदेशे, शिंच इति षकारादिः भवति, मूर्धन षकारादिः भवति, अत्र न भवितुमर्हति। कथं न भवितुमर्हति? यतोहि अयम् आदिः भवति, अतः आदि विधानसत्वात् तत्र न भवितुमर्हति। एवं त्यदादि विधि अपि न स्यात्। त्यदादि विधि त्यदादीनाम हित सूत्रेण अत्व विधानम् कुत्र स्यात्? यत्र केवलम् एकमेव स्वरूपं भवति, यथा तत् इति, तत्र तु त्यदादीनाम हित्यत्वं स्यात्। किन्तु त्यत् इत्यत्र न स्यात्। त्यद स्याः इत्यत्र न स्यात्, त्यदादीनाम इति अत्व विधि। अतः अत्र दोषः। एवं संयोगादिलोप विषये संयोगादिलोपः यहैव स्यात् मंक्ता मस्य धातु इत्यत्र मंक्ता इत्यत्र मंक्तव्यम् इत्यत्र न स्यात् संयोगादिलोपः। एवं कुत्व विषये अपि वर्तते, यहैव स्यात् पक्ता पच धातुः अत्र तु स्यात्, किन्तु मंक्तव्यम् इत्यत्र न स्यात् संयोगादिलोपः। एवं कुत्वमपि पक्ता इत्यत्र स्यात् पक्तव्यम् इत्यत्र न स्यात्। एवं ढत्वं लेढा इत्यत्र स्यात् लेढव्यम् इत्यत्र न स्यात्। एवं भषभावः अभुत्सि इत्यत्र तु स्यात् अभुत्साताम् इत्यत्र न स्यात् भषभावः। एवं षत्व विषयेपि यहैव स्यात् द्रष्टा इत्यत्र प्रजस्याजभाजच्छरांशः इत्यनेन यः षकार विधानं भवति द्रष्टा इत्यत्र स्यात् द्रष्टव्यम् इत्यत्र न स्यात्। एवं णत्व विषयेपि तथैव वर्तते, यहैव स्यात् माशवापेण, किन्तु माशवापाणाम् इत्यत्र तु न स्यात् णत्वम्। एवं एते दोषाः अत्र उपस्थापिताः। अग्रे तावत् तस्मिन् विषये अत्र विचारयति भाष्यकारः किं करणीयमत्र। एते भूयांसः दोषः अत्र उपस्थापितः। उच्यते एते दोषाः समा भूयांसो वा तस्मान्नार्थः अनया परिभाषया। एते दोषाः समा भूयांस, समाः सन्ति भूयांसः वा सन्ति। एतेषु दोषेषु सत्सु इयं या परिभाषा स न करणीया तस्य प्रयोजनं नास्ति। तत्रुक्तम् एवं न करणीयम्। न हि दोषाः सन्ति इति परिभाषा न वक्तव्या। यतोहि यत्किमपि विधानं भवति नियमो वा भवति तत्र दोषाः अपि सन्ति गुणाः अपि सन्ति। तो नहीं दोषाः सन्ति इति परिभाषा न कर्तव्या। लक्षणं वा न प्रणेयम्। लक्षणं यदा क्रियते दोषाः अपि भविष्यन्ति। अतएव तत्र लक्षणादि विषये
दोषत्रयं दत्तं वर्तते, अव्याप्ति अतिव्याप्ति असंभव एवं रूपेण त्रयः दोषाः तत्र दत्ताः सन्ति। तद्दोषाः तु आगच्छन्त्येव। अतः तेषां विषये विचारः भवति। अतः अत्रापि अनन्तविकारेऽन्त्य सदेशस्य इति परिभाषा अपि तथैव करणीया। एवं न यद् विघ्नभयात् कार्यं न करणीयं। भिक्षुकाः सन्ति, स्थाल्यो नाधिश्रियन्ते एवं न भवति। यदा भोजनस्य निर्माणं भवति, अनेके भिक्षुकाः आगच्छन्ति, अतः अद्यतः गृहे भोजनस्य निर्माणमेव न भवतु, तर्हि भिक्षुकाः कथम् आगमिष्यन्ति? ते एव न भवति। न भिक्षुकाः सन्ति इति स्थाल्यो नाधिश्रियन्ते, न च मृगाः सन्ति इति यवाः नोप्यन्ते। यवाः यदा उत्पद्यन्ते तेषां पादपस्वरूपं यदा भवति, तदा मृगाः आगत्य यवक्षेत्रे तत्र यवाङ्कुरान् भक्षयन्ति। तर्हि एते बराकाः मृगाः आगत्य यवाङ्कुरान् चरन्ति इति कृत्वा एतस्मात् वर्षात् अनन्तरं यवाः नोप्स्यामि इति न पश्यामि इति कश्चन वदति। तेऽपि आगच्छन्ति, तेषां मारणं भवति, यवारोपणमपि जायते। न च मृगाः सन्ति इति यवानोप्यन्ते, एवं दोषाः खल्वपि साकल्येन परिगणिताः प्रयोजनानाम् उदाहरणमात्रम्। दोषाः खल्वपि साकल्येन परिगणिताः के दोषाः भवन्ति, एतस्याः परिभाषा स्वीकारे। अनन्तरं तत्र किं करणीयम्? अत्र तो दोषाः खल्वपि साकल्येन परिगणिताः प्रयोजनानाम् उदाहरणमात्रं। प्रयोजनं केवलम् उदाहरणमात्रं दत्तं वर्तते। कुत एतत्? न हि दोषाणां लक्षणमस्ति, दोषाणां स्वरूपं किमपि तादृशं नास्ति। तस्मात् यानि एतस्याः परिभाषायाः प्रयोजनानि सन्ति, तदर्थम एषा परिभाषा करणीया। अथ च ये दोषाः अत्र दत्ताः सन्ति, तेषां समाधानं करणीयम्। प्रतिविधेयं दोषेषु इति भाष्यकारः वदति। इदं प्रतिषिध्यते। तत्र एवं अत्र विचारः समागतः यत् यानि एतस्याः परिभाषा प्रयुक्तार्थम् एषा परिभाषा करणीया। ये एतस्याः परिभाषा स्वीकार्ये दोषाः गच्छन्ति, तेषां दोषाणां समाधानम् करणीयं प्रतिविधेयं दोषेषु इत्यस्य तात्पर्यं वर्तते। अग्रे तावत् दोषाणां निरास विषयेपि किञ्चित् चिन्तनं वर्तते। अत्र वार्तिककारः कथयति उदात्त निर्देशात् सिद्धं यत्र एषा परिभाषा इष्यते तत्र उदात्त निर्देशः करणीयः। ततो वक्तव्यं भवति अनन्त विकारेऽन्त्य सदेशस्य कार्यं भवति इति उदात्त निर्देशः। अनंत विकारेऽन्त्य सदेश सदृशम। तो एवं अत्र उच्यते यत्र एषा परिभाषा इष्यते तत्र उदात्त निर्देशः करणीयः। ततो वक्तव्यम् अनंत विकारेऽन्त्य सदेशस्य कार्यं भवति उदात्त निर्देशे। उदात्त निर्देशे कार्यं भवति इति एवं रूपेण कथनीयम्। प्रश्नः भवति अयि भो तर्हि उदात्त निर्देशः कर्तव्यो वा?
यतोहि भवान् उदात्तनिर्देशस्य विषये कथयति। भाष्यकारः कथयति न कर्तव्यः। यत्रैव अन्त्यसदेशश्चानन्त्यसदेशश्च युगपत् समवस्थितौ तत्र एषा परिभाषा भवति। दोषेषु च अन्यत्र अन्त्यसदेशः अन्यत्र अनन्त्यसदेशः अन्यत्र अन्त्यसदेशः अन्यत्र अनन्त्यसदेशः। तो प्रयोजनेषु पुनः तत्रैव अन्त्यसदेशश्च अनन्त्यसदेशश्च इति स्वरूपम् आयाति। तत्र किं करणीयं? तत्र उच्यते यथा जातीयकानि खल्वपि आचार्येण प्रयोजनानि पठितानि यानि उभयवन्ति भवन्ति इदमेकं यथा दोषाः तथा ब्रोरुबधा ग्रहणमिति अविभर्भवान् तच्चापि क्रियते न्यास एव। तात्पर्यं किमस्ति? एतस्य भाष्यग्रन्थस्य अत्र एवमस्ति तथा जातीयकानि खल्वपि आचार्येण प्रयोजनानि पठितानि। यादृशी परिभाषा वर्तते, यादृशम् उदाहरणं वर्तते, तद्रूपेणैव अत्र व्याख्यानं जातं वर्तते परिभाषायाः। तथैव प्रयोजनम् अपि उक्तं वर्तते। तत्र अस्माकं कृते प्रयोजनं कस्य भवति? यानि उभयवन्ति भवन्ति, अर्थात अजातीयकान्यपि सन्ति एवं जातीयकान्यपि सन्ति, उभयवन्ति प्रयोजनं भवति। इदमेकं यथा दोषः तथा ब्रोध रूपधा ग्रहणम्। इदम् एकः यथा दोषः एवं अत्र उच्यते अत्र उदात्तनिर्देशः न करणीयः। यत्रैव अन्तसदेशः च अनन्तसदेशः युगपत् समवस्थितौ तत्र एषा परिभाषा भवति। दोषेषु च अन्यत्र अन्त्यसदेशः अन्यत्र अनन्तसदेशः। प्रयोजनेषु पुनः तत्रैव अन्त्यसदेशश्च अनन्तसदेशश्च इति जायते। यथा जातीयकानि एवं कथितमस्ति अद्य अत्र यथा जैतानिकानि खल्वपि आचार्येण प्रयोजनानि पठितानि यानि उभयवन्ति भवन्ति। इदमेकं यथा दोषः तथा ब्रोरुबधा ग्रहणम् इति अभिभर्भवान् इत्यत्र दोषः आयाति। तच्चापि क्रियते न्यास एव। क्रियते न्यास एव इत्यस्य तात्पर्यं किं वर्तते? यादृशं स्वरूपं वर्तते तादृशमेव स्वरूपम् एतस्याः परिभाषायाः सूत्रस्य च भवतु। ये अत्र दोषाः समायान्ति तेषां समाधानम् अत्र कैयकाडिरीत्या अत्र करणीयम्। एवं रीत्या एतत् सूत्रम् अत्र सम्पूर्णं भवति। अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।